पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ नमो भगवते वासुदेवाय। अथ सहस्रनाम। विश्वं विष्णोर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृद्भूतभूद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगो विदं नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशव पुरुषोत्तमः सर्वशर्व शिवस्थाणुर्भूतादिनिर्धिरव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वरः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टस्थविष्ठस्थविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रतर्दनः प्रभूत स्त्रीककुद्धाम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भ भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरो व्याल प्रत्यय सर्वदर्शनः अज सर्वेश्वर सिद्ध सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगो विनिश्रितः वसुर्वसुमना सत्य समात्मा संमितः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषकृतिः रुद्रो बहुशिरा बभ्रु विश्वयोनि शुचिश्रवाः अमृत शाश्वत स्थाणुर्वरारोहो महातपाः सर्वग सर्वविद्भानु विश्वक्सेन जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्ष सुराध्यक्ष धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाद्विजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामन प्रांशुरमोघो शुचिरुर्जितः अतीन्द्र सङ्ग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी विराह माधवो मधु अतीन्द्रियो महामायो महासाहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य बभू श्रीमान् मेयात्मा महादृधृक् महेशसो महीभर्ता श्रीनिवास सतङ्गतिः अनिरुद्ध सुरानन्दो गोविन्दो गोविदम्पतिः मरीचिर्दमनोहंस सुपर्णो भुजगत्तमः हिरण्यलाभसुतपा पद्मनाभ प्रजापतिः अमृत्यु सर्वदृक्सिंह सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षण शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो। निमिषस्रग्वि वाचस्पतिरुदारधिः। अग्रणी ग्रामणी श्रीमन्यायो नेता समीरणः। सहस्रमूर्धभीष्वात्मा सहस्राक्ष सहस्रपात्। आवर्तनो निभृतात्मा संवृत सम्प्रमर्दनः। अह संवर्तको बह्निरनिलो धरणीधरः। सुप्रसाद प्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः। सत्कर्ता सत्कृत साधुर्जह्नु नारायणो नरः। असङ्ख्येय प्रमेयात्मा विशिष्ट शिष्टकृच्छुचिः। सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधनः। वृषाहि वृषभो विष्णुर्वृष पर्वा वृषोद्धरः। वर्धनो वर्धमानश्च विविक्त श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूप शिपिविष्ट प्रकाशनः। ओजस्तेजो द्युतिधर प्रकाशात्मा प्रतापनः। रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रशुभास्करद्युतिः। अमृतांशुद्भवो भानुशशबिन्दुसुरेश्वरः। औषधं जगदसेतु सत्यधर्म पराक्रमः। भूतभव्य भवन्नाथ पवन पावनो नरः। कामः कामकृत्कान्त काम काम प्रद प्रभुः। युगादिकृद्युगावर्तो नैकमायो महाशनः। अदृश्य व्यक्तरूपश्च सहस्रजिदनन्तजित्। इष्टो विशिष्ट शिष्टेष्ट शिखण्डी नहुषभृशः। क्रोधः क्रोधकृत्कर्ता विश्वबाहु महीधरः। अच्युत प्रथित प्राण प्राणदो वासवानुजः। अपङ्निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः। स्कन्द स्कन्दधरो धुर्यो वरदो वायुवाहनः। वासुदेव बृहद्भानुरादिदेव पुरन्दरः। अशोकोस्तारणस्तारशूरशौरिजनेश्वरः। अनुकूला शतावर्त पद्मी पद्मनिवेक्षणः। पद्मनाभोरविन्दाक्ष पद्मगर्भ शरीरभृत्। महार्दिरिद्धवृद्धात्मा महाक्षो गरुडध्वजः। अतुल शरभो भीम समयज्ञो हविर्हरिः। सर्वलक्षण्यलक्षण्यो लक्ष्मीवान् समितिञ्जयः। भिक्षरो रोहितो मार्गो हेतुर्दामोदरसः। महीधरो महाभागो वेगवानामिताशनः। उद्भव क्षमणो देव श्रीगर्भ परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहः। व्यवसायो व्यवस्थान संस्थान स्थानदध्रुवः। परर्धि परमस्पष्टस्तुष्ट पुष्ट सुवेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो नयः। वीरशक्तिमतां श्रेष्ठो धर्म धर्म विदुत्तमः। वैकुण्ठ पुरुष प्राण प्राणद प्रणव पृथुः। हिरण्यगर्भ शत्रुघ्नो व्याप्त वायुरधक्षजः। ऋतुसुदर्शन काल परमेष्टि परिग्रहः। उग्र संवत्सरो दक्ष विश्रामो विश्वदक्षिणः। विस्तार स्थावर स्थाणु प्रमाणं बीजमव्ययम्। अर्थो महाकोशो महाभोगो महाधनः। अनिर्विण्णस्तविष्टो भूर्धर्मयूपो महामखः। नक्षत्र नेमि नक्षत्रि क्षमक्षाम समीहनः। यज्ञ युज्यो महेज्यश्च क्रतु सत्रं सतं गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रत सुमुख सूक्ष्म सुघोष सुखद सुहृत्। मनोहरो जित क्रोधो वीरबाहुर्विदारणः। स्वापन स्ववशो व्यापी नैकात्मा नैककर्मकृत्। वश्चरो वश्चलो वश्यि रत्नगर्भो धनेश्वरः। धर्मगुप्धर्मकृद्धर्मी सदा सक्षरमक्षरम्। अभिज्ञाता सहस्रांशु विधाता कृतलक्षणः। गभस्ति नेमि सत्त्वस्थ सिंहो भूत महेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः। शरीरभूतभृद्भोक्ता कवीन्द्रो भूरिदक्षिणः। सोमपो मृदप सोम पुरुजित्पुरुषोत्तमः। विनयो जय सत्यसन्धो दाशर्ह सात्वतं पतिः। जीवो विनयिता साक्षी मुकुन्दोमितविक्रमः। अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः। अजो महार्ह स्वभाव्यो जितमित्रप्रमोदनः। आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमः। महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः। त्रिपादस्त्रिदशाध्यक्षो महाशृङ्ग कृतान्तकृत्। महावराहो गोविन्द सुषेण कनकङ्गदे। गुह्यो गभीरो गहनो गुप्तचक्र गदाधरः। वेदा स्वङ्गजित कृष्ण दृढ सङ्कर्षणच्युतः। वरुण वारुण वृक्ष पुष्पराक्षो महामनः। भगवान् भगहानन्दी वनमाली हलायुधः। आदित्यो ज्योतिरादित्य सहिष्णुर्गति सत्तमः। सुधन्याखण्ड परशुर्दारुणो द्रविणप्रदः। दिवस्पृक् सर्वदृग्दासो वाचस्पतिरयो निजः। त्रिसाम सामग साम निर्वाणं भेषजं भिषक्। सन्न्यास कृच्छम शान्तो निष्ठ शान्ति परायणः। शुभाङ्ग शान्ति दशष्ट कुमुद कुमलेशयः। गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः। अनिवर्ति निवृत्तात्मा संक्षिप्ताक्षेमकृच्छिवः। श्रीवाश्च भक्ष श्रीवास श्रीपति श्रीमताम्बरः। श्रीदश्रीश श्रीनिवास श्रीनिधि श्रीविभावनः। श्रीधर श्रीकर श्रेय श्रीमल्लोकोत्रयाश्रयः। स्वक्ष शृङ्ग सदानन्दो नन्दिर्ज्योतिर्गणेश्वरः। विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः। उदीर्ण सर्वतश्चक्षुरनिश शाश्वतस्थिरः। भूषयो भूषणोर्भूतिर्विशुकोशोकनाशनः। अर्चिष्मानर्चित कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्ध प्रतिरथ प्रद्युम्नोमित विक्रमः। कालनेमि निहावीर शौरिशूर जनेश्वरः। त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः। कामदेव कामपाल कामिकान्त कृतगमः। अनिर्देश बभुर्विष्णु वीरोऽनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृद् ब्रह्म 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 विवर्धनः। ब्रह्मविद् ब्राह्मणो ब्रह्मि ब्रह्मज्ञो ब्रह्मणप्रियः। महाक्रमो महाकर्म महातेजा महोरगः। महाक्रतुर्महायज्ञ महायज्ञो महाहविः। स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः। पूर्णपुरयिता पुण्य पुण्यकीर्तिरनामयः। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेव वसुर्वसुमनाहविः। सद्गति सत्कृति सत्ता सद्भुति सत्परायणः। शूरसेना यदुश्रेष्ठ सन्निवास सुयामुनः। भूतवासो वासुदेव सर्वासु निलयो नलः। दर्पः दर्पदो दृप्तो दुर्धरोऽथ पराजितः। विश्वमूर्तिर्महामूर्ति दीप्तमूर्ति च मूर्तिमान्। अनेकमूर्तिरव्यक्त शतमूर्ति शताननः। एकोनैक सर्वका किं यत्तत्पदमनुत्तमम्। लोकबन्धु लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी। विरहा विषमशून्य धृतशिराचलश्चलः। अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक्। सुमेधा मेधजो धन्य सत्यमेधा धराधरः। तेजो वृषोदितिधरः सर्वशस्त्रभृतङ्बरः। प्रग्रहो निग्रहो व्यग्रो नैकशृङ्ग गदाग्रजः। चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः। चतुरात्मा चतुर्भावश्चतुर्वेद विदेकपात्। समावर्तो निवृतात्मा दुर्जयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दुराभासो दुरारिः। शुभाङ्गो लोकसारङ्ग सुतं तुस्तन्तु वर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भव सुन्दर सुन्दो रत्ननाभ सुलोचनः। अर्को वाजसन शृङ्गी जयन्त सर्वविजयी। सुवर्णबिन्दुरक्षोभ्य सर्वभागीश्वरेश्वरः। महाहृदो महाकर्तो महाभूतो महानिधिः। कुमुद कुन्दर कुन्द पर्जन्य पावनो नीलः। अमृतंशोऽमृतबभुः सर्वज्ञ सर्वतोमुखः। सुलभ सुब्रत सिद्ध शत्रुजित् शत्रुतापरः। न्यग्रोधो दुम्बरश्वत्थश्चाणुरन्ध्रनिषूदनः। सहस्रार्ची सप्तजीव सप्तिधा सप्तवाहनः। अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः। आणु बृहत्कृशस्थूल गुणभिर्निर्गुणो महान्। अधृत स्वधृत स्वांश प्राग्वंशो वंशवर्धनः। भारभृत्कथितो योगी योगीश सर्वकामदः। आश्रमाश्रमण क्षाम सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमायिता दमः। अपराजित सर्वसहो नियन्ता नियमो यमः। सत्त्ववान् सात्विक सत्य सत्य धर्म परायणः। अभिप्राय प्रियर्होः प्रियकृत् प्रीतिवर्धनः। विहाय सगतिर्ज्योति सुरुचिरित भुग्विभुः। रविर्विरोचन सूर्य सविता रविलोचनः। अनन्तो हुत भुद्भोक्ता सुखदो नैकजोऽग्रजः। अनिर्विण्ण सदामर्षि लोकाधिष्ठानमद्भुतः। सानात् सनतन तम कपिल कपिरव्ययः। स्वस्ति ध स्वस्ति कृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः। अरौद्र कुण्डली चक्री विक्रम्यूर्जित शासनः। शब्दतिग शब्दसाः शिशिर शर्वरीकरः। अक्रूर पेशलो दक्षो दक्षिण क्षामिणम्बरः। विद्युत्तमावितभय पुण्यश्रवण कीर्तनः। उत्तराणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। वीरः रक्षण सन्तो जीवन पर्यवस्थितः। अनन्तरूपोऽनन्त श्रीजितमन्युर्भयापहः। चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिभूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः। जननो जन जन्मादि भीमो भीम पराक्रमः। आधार निलयो दाता पुष्पहास प्रजागरः। ऊर्ध्वग सत्पथाचार प्राणद प्रणवापणः। प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः। तत्त्वं तत्त्वो विदेकात्मा जन्म मृत्यु जरातिगः। भूर्भुवः स्वस्तरुस्तार सपिता प्रपितामहः। यज्ञो यज्ञपतिर्यज्वा यज्ञो यज्ञवाहनः। यज्ञभृद्यज्ञकृद्यज्ञ यज्ञभुग्यज्ञसाधनः। यज्ञान्तकृद्यज्ञगुह्य मन्त्रमन्त्राद एव च। आत्मयोनि स्वयं जातो वैखानसामगायनः। देवकी नन्दन स्रष्टा क्षितिश पापनाशनः। शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः। रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः। ॐ सर्वप्रहरणायुध ॐ नमः इति। अथ फलश्रुतिः। इतीदं कीर्तनीयस्य केशवस्य महात्मनः। नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं। य इदं शृणुयात् नित्य यश्चापि परिकीर्तयेत्। न शुभं प्राप्नुयात् किञ्चित् सोन्मुत्रेह च मानवः। वेदान्त गो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत्। वैश्यो धन समृद्धो यात् क्षुद्रसुखम् अवाप्नुयात्। धर्मार्थी प्राप्नुयात् धर्म अर्थार्थी चार्थमाप्नुयात्। कामान् वाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम्। भक्तिमान्य सदोत्थाय शुचिस्तद्गतमानसः। सहस्रं वासुदेवस्य नाम्नमेतत् प्रकीर्तयेत्। यः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च। अचलं श्रियमाप्नोति श्रेय प्राप्नोत्यनुत्तमम्। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। भवत्यरोगदितिमान् बलरूपगुणान्वितः। रोगार्तो मुच्यते रोगान् बद्धो मुच्येत बन्धनात्। भयान्मुच्येत भीतस्तु मुच्येतापन्नापदः। दुर्गान्यतीतरत्याशु पुरुष पुरुषोत्तमम्। स्तुवन्नाम सहस्रेण नित्यं भक्ति समन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेव परायणः। स सर्वपापाविशुद्धात्मा याति ब्रह्म सनातनम्। न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित्। जन्म मृत्युर्जरा व्याधि भयं नैवोपजायते। इमं स्तवमधीयान श्रद्धा भक्ति समन्वितः। युज्येतात्मा सुखशान्ति श्रीधृति स्मृति कीर्तिभिः। न क्रोधो न च माश्चर्यं न लोभो न शुभामतिः। भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे। द्यौसा चन्द्रार्क नक्षत्र खन्दिशो भूर्महोदधिः। वासुदेवस्य वीर्येण विधृतानि महात्मनाः। ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम्। इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं धृतिः। वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च। सर्वागमानमाचार प्रथमं परिकल्पते। आचारा प्रभवो धर्मो धर्मस्य प्रभुरच्युतः। ऋषयः पितरो देवा महाभूतानि धातवः। जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम्। योगज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्म च। वेदाशास्त्राणि विज्ञानम् एतत्सर्वं जनार्दनात्। एको विष्णुर्महद्भूतं पृथक् भूतान्यनेकशः। त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वो भुगाब्दयाः। इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितम्। पठेद्य इच्छेत् पुरुषा श्रेय प्राप्तुं सुखानि च। विश्वेश्वरमजं देवं जगतः प्रभवाप्ययम्। भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम्। अर्जुनोवाच पद्मपत्र विशालाक्ष पद्मनाभ सुरोत्तम। भक्तानामनुरक्तानां त्राता भव जनार्दन। श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव। सोऽहमेकेन श्लोकेन स्तुत एव न संशयः। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे। सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियोगधारिणे नमः। नमः कमलनाभाय नमस्ते जलशायिने। नमस्ते केशवानन्त वासुदेव नमस्तु ते। वासनाद् वासुदेवस्य वासितं भुवनत्रयं। सर्वभूतानि वासोऽसि वासुदेव नमस्तु ते। नमो ब्रह्मण्य देवाय गोब्राह्मणहिताय च। जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। आकाशात् पतितं तोयं यथा गच्छति सागरं। सर्वदेवा नमस्कारः केशवं प्रति गच्छति। एष निष्कण्टकपन्था यत्र सम्पूज्यते हरिः। कुपथं तं विजानीयात् गोविन्दरहितागमम्। सर्ववेदेषु यत्पुण्यं सर्वतीर्थेषु यत्फलं। तत्फलं समवाप्नोति स्तुत्वा देवं जनार्दनम्। यो नरः पठते नित्यं त्रिकालं केशवालये। द्विकालमेककालं वा क्रीडन् सर्वं व्यपोहति। दह्यन्ते रिपवस्तस्य सौम्या सर्वे सदाग्रहाः। विलीयन्ते च पापानि स्तवे हस्मिन् प्रकीर्तिते। येन ध्याता श्रुतो येन येनायं पठ्यते स्तवः। दत्तानि सर्वदानानि सुरा सर्वे समार्चिताः। इह लोके परे वापि न भयं विद्यते क्वचित्। नाम्नां सहस्रं योधीते द्वादश्यां मम सन्निधौ। शनैर्दर्हति पापानि कल्पकोटिशतानि च। अश्वत्थ सन्निधौ पार्थ तुलसी सन्निधौ तथा। पठेन्नाम सहस्रं तु गवां कोटिफलं लभेत्। शिवालये पठेन्नित्यं तुलसी वनसंस्थितः। नरो मुक्तिमवाप्नोति चक्रपाणिर्वचो यथा। ब्रह्महत्यादिकं घोरं सर्वपापं विनश्यति। विलयं यान्ति पापानि चान्यपापस्य का कथा। सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। इति श्रीमन्महाभारते शतसहस्रं संहितायां वैयासिक्यां मानुशासनिकपर्वणि दानधर्मे भीष्मयुधिष्ठिरसंवादे श्रीविष्णुदिव्यसहस्रनामस्तोत्रं सम्पूर्णम्।